यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः ॐ स्वः जुं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात्। ॐ भूर्भुवस्सुः
पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं
जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः
जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं
यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः
हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हं जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे
वर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं
जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं ह्रौं ॐ ह्रौं जुं स्वः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ स्वः
जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ सः जूं हां हां जूं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं
यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं ॐ हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः ॐ शः जुं हं जुं सः ॐ भूर्भुवस्सुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुः
स्वः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुवः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुवः ॐ सः जूं हां ॐ हां जूं सः ॐ भूर्भुवस्सुवः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुच्यमामृतात् ॐ भूर्भुवस्सुवः ॐ सः जूं हां